गणानान्त्वा गणपतिगुं हवामहे कविं कवीणामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नूतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपत्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवा तोकायतनया यशय्योः विश्वानि नो दुर्गः जातवेधः सिन्धुन्ननावा दुरितातिपर्षी अग्ने अत्रिवन्मनसा गृणानो ओस्माकं बोध्यविता तनूनाम् कृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीध्यो अध्वरेषु सनाच होता नव्यश्च सत्सी स्वाञ्चा आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्वा गोभिर्जुष्टमयुजो निषिक्तं तवे एन्द्रविष्णोरनुसञ्चरेमा नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।